श्री विष्णुनाम सहस्रनाम स्तोत्रं प्रारम्भम्। वैशम्पायन उवाच श्रुत्वा धर्मानशेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवं पुनरेवाभ्यभाषत। युधिष्ठिर उवाच किमेकं दैवतं लोके किं वाप्येकं परायणं स्तुवन्तः कमर्चन्तः प्राप्नुं युर्मानवः शुभं को धर्मः सर्वधर्माणां भवतः परमो मतः। किं जपन्मुच्यते जन्तुर्जन्म संसारबन्धनात्। श्रीभीष्म उवाच जगत्प्रभुं देवदेवमनन्तं पुरुषोत्तमं स्तुवन्नामसहस्रेण पुरुषः सततोत्थितः तमेव चाच्च यन्नित्यं भक्त्या पुरुषमव्ययं ध्यायन् स्तुवन्नमस्यञ्च यजमानस्तमेव च। अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्तुवन्नित्यं सर्वदुःखातिगो भवेत्। ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम्। श्रीविष्णुसहस्रनामस्तोत्रम् येष मे सर्वधर्माणां धर्मोऽधिका तमो मतः। यद्भक्ता पुण्डरीकाक्षं स्तवैरर्चेन्नरः सदा परमां यो महत्तेजः परमं यो महत्तपः परमं यो महद्ब्रह्म परमं यः परायणम्। पवित्राणां पवित्रयो मङ्गलानां च मङ्गलम् दैवतं देवतानां च भूतानां यो व्ययः पिता यतः सर्वाणि भूतानि भवत्यादियुगागमे यच्चिञ्च प्रलयं यान्ति पुनरेव युगक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नामसहस्रं ये शृणुपापभयापहम्। यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये। ऋषिर्नाम्नां सहस्रस्य वेदव्यासो महामुनिः
छन्दोनुष्टपु तदा देवो भगवान् देवकीसुतः अमृतायुद्भावो बीजं शक्तिर्देविकी नन्दनः त्रिसामा हृदयं तस्य शान्त्यर्थे विनियुज्यते। ॐ नमो भगवते वासुदेवाय। ॐ विश्वं विष्णुर्वषट्कारो भूतभव्यभवत्प्रभो भूतकृत् भूतभृद् भावो भूतात्मभूतभावनः श्रीविष्णुसहस्रनामस्तोत्रम् भूतात्मा परमात्मा च मुक्तानां परमागति अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदां नेता प्रधानपुरुषेश्वरः नारसिंहवपु श्रीमान् केशवः पुरुषोत्तमः सर्वः सर्वशिवः स्थाणुर्भूतादिनिधिरव्ययः सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयंभुः शम्भुरादित्यः पुष्कराक्षो महास्वनः अनादिनिधनो दाता विधाता धातुरुत्तमः अप्रमेयो हृषिकेशः पद्मनाभो परप्रभो पद्मनाभो मरप्रभो विश्वकर्मा मनुस्त्वष्टा सविशः सविरो ध्रुवः अग्राह्यः शाश्वतः कृष्णो लोहिताक्षः प्रथर्दनः प्रभूत ककुब्धाम पवित्रं मङ्गलं परम् ईशानः प्राणादः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः अनुत्तमो दुरादर्शः कृतज्ञः कृतिरात्मवान् सुरेशः शरणं शर्म विश्वरेता प्रजाभवः।
अहा संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिस्मृतः श्रीविष्णुसहस्रनामस्तोत्रम् वसुर्वसुमनः सत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभुर्विश्वयोनिश्चुचिस्रवः अमृतशाश्वतः स्थाणुर्वरारोहो महातपः सर्वगः सर्वविद्वानुर्विश्वक्सेनो जनार्दनः वेदो वेदविदव्यांगो वेदांगो वेदवित्कवेः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृतात्कृतः चतुरात्मा चतुर्मुखश्चतुर्धष्टश्चतुर्भुजः ब्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजा अनघो विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनः प्रांसुरमोघसुचिरुत्तिजितः अतीन्द्रः संग्रह सर्गो धृतात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरहो माधवो मधुः अतीन्द्रियो महामायो महोत्सहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महोद्युतिः अनिर्देश्य वभो श्रीमानमेयात्मा महान्द्रेक्तु महेश्वासो महीभर्ता श्रीनिवासः सतांगते अनिरुद्धसुरानन्दो गोविन्दो गोविन्दपते मरीचिर्दमनो हंससुपर्णो भुजगोत्तमः हिरण्यनाभः सुतभापद्मनाभः प्रजापति अमृत्युः
सर्वद्युक्सिंहः सन्धातसन्धिमान् स्थिरः अजो दुर्मर्शनः सहस्राविश्रुतात्मसुरिरोः सुरारिहो गुरुर्गुरुतमो धाम सत्यः सत्यपराक्रमः निमिषो निमिषः सृग्रीवाचस्पतिरुधारधी अग्रनीर्गमने श्रीमान्यायो नेता समीरनः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रापात् अवर्तनो निवृत्तात्मसंवृत्तः संप्रमर्दनः संवर्तको मह्निरनिलो वर्णीधरः सुप्रसादः प्रसन्नात्मा विश्वदृग्नु स्वभुग्निभुः सत्कर्ता सत्कृतः साधुर्जहुर्नारायणो नरः असंख्येयो प्रमेयात्मा विशिष्टः शिष्टकृत् शुचिः सिद्धार्थः सिद्धसंकल्पः सिद्धिदः सिद्धिसाधनः वृषा हि वृषभो विष्णुर्वपर्व वृषोदरः वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः सुभुजो दुर्धरो वाग्मि महेन्द्रो वसुधो वसुः नैकरूपो बृहद्रूपः शिपि विष्णुः प्रकाशनः ओजस्तेजोद्युतिधरः प्रकाशात्मा प्रतापनः रुद्धः स्पष्टाक्षरो मंत्रश्चंद्रासुर्भास्कर द्युतिः अमृतांशोद्भवो भानुः शशबिन्दुः सुरेश्वरः औषधं जगतः सेतुः सत्यधर्मपराक्रमः भूतभव्यभवन्नादः पवनः पावनो नलः कामहो कामकृत्कान्तः कामः कामप्रदः प्रभु युगादिकृत् युगावर्तो नैकमायो महासनः
अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्तजेत् इष्टो विशिष्टः शिष्टेष्टः शिखण्डी नहुषो वृषः क्रोधो क्रोधकृत्कर्ता विश्वबाहुर्महीरधरः अच्युतः अच्युतः प्रदतः प्राणः प्राणदो वासमवानुजः अहं पानिधिरधिष्ठानम प्रमत्तः प्रतिष्ठिता स्कन्दः स्कन्दधरो दुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेवः पुरन्दरः अशोकस्तारणस्तारः सूरः सौरीर्जनेश्वरः अनुकूलः शतवर्तः पद्मिनीवेक्षणः पद्मनाभो रवीन्द्राक्षः पद्मगर्भः शरीरभृत् महर्दिर्बुद्धो वृद्धात्मा महाक्षो गरुडध्वजः अतुलः शरभो भीमः समयज्ञो हविर्नरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः विक्षरो रोहितो मार्गो हेतुर्दामोदरः सः महीधरो महाबाहो वेगवानमिताशनः उद्भवः क्षोभनो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहा व्यवसायो व्यवस्थानः संस्थानः स्थानदो ध्रुवः परर्दिः परमः स्पष्टस्तुष्टः पुष्टः शुभेक्षणः रामो विरामो विराजो मार्गो नेमो नयो नमः वीरः शक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः पृथुः हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरधोक्षज्ञः ऋतुसुदर्शनः कालः परमेष्टि परिग्रह उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारः
स्थावरः स्थाणु प्रमाणं बीजमव्ययम् अर्धो नर्धो महाकोशो महाभोगो महाधनः ॐ अनिर्विण्णः स्तविष्णो भूर्धार्मयूपो महामुखः नक्षत्रनेमिर्नक्षत्री क्षमः क्षामः समीहनः यज्ञयुज्यो महेज्यचक्रधो सत्रं सताङ्गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुव्रता सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृत् मनोहरो जितक्रोधो वीर बाहुर्विदारुणः स्वापनः स्ववसो व्यापि नैकात्मा नैकर्मकृत् वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मकृद् धर्मगुप् धर्मी सदसत् क्षरमक्षरम् अविज्ञाता सहस्रां सुरविदाता कृतलक्षणः गवस्तिनेमिः सत्त्वसः सत्त्वसः सिंहा भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रो भूरिदक्षिणः सोमपोमृतपः सोमः पुरुषोत्तमः विनयोजयः सत्यसन्धो दासार्हः सात्वतां पतिः जीवो विनयिताक्षी मुकुन्दो मितविक्रमः अम्बो निधिरनन्तात्मा महादतिशयोऽन्तकः अजो महार्हः स्वाभाव्योजितामित्रः प्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मा त्रिविक्रमः महर्षि कपिलाचार्यः कृतज्ञो मेदिनीपतिः त्रिपदस्त्रिदशाध्यक्षः महाशृङ्गः कृतान्तकृत् महावराहो गोविन्दः सुखेशनः सुषेणः कनकाङ्गधे गुह्यो गभीरो गहनो गुप्तचक्रधरः वेदः स्वाङ्गोजितः कृष्णो दृढः सङ्कर्षणोच्युतः
वर्णो वर्णो वृक्षः पुष्कराक्षो महामनः भगवान् नन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुर्गते सत्तमः सुधन्वा गण्डपरशु दारुणो द्रविणप्रदः दिवः स्मृ सर्वधृक् व्यासो वाचस्पतिर्योनिजः त्रिसामो सामगः सामनिर्वणं निर्वाणं भेषजं विषक् संन्यासकृत्समः शान्तो निष्ठा शान्तिः परायणं शुभांगः शान्तिधे शान्तिदः षष्ठा कुमुदः कुवलेशायः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ती निवृत्तात्मा संक्षेप्ता क्षेमकृत् शिवः श्रीवत्सवक्षः श्रीनिवासः श्रीपते श्रीमतांवरः श्रीधः श्रीशः श्रीनिवासः श्रीनिधिः श्रीविभावनः श्रीधरः श्रीकरः श्रेयः श्रीमान् लोकत्रयाश्रयः स्वक्षः स्वंगः सथानन्दो नन्दिर्ज्योतिर्गणेश्वरः विधेयात्मसत्कीर्तिचिञ्च संशयः ॐ उदीर्णः सर्वतक्षुरनीशः शाश्वतः स्थिरः भूषयो भूषणो भूतिर्विशोकः शोकनाशनः अर्चिष्मार्चितः कुम्भो विशुद्धात्मा विशोदनः अनिरुद्धो प्रतिरधः प्रद्युम्नो मितविक्रमः कालनेमिनः वीरः शौरिः सूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिहो हरे हरे कामदेवः कामपालः कामीकान्तः कृतागमः अनिर्देश्यवर्पुर्विष्णुर्वीरो नन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृद् ब्रह्मा ब्रह्मविवर्धनः ब्रह्मविद् ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रयो महाकर्मा
महातेजा महोरगः महाक्रतुर्महायज्वा महायज्ञो महोहविः स्तव्यः स्तवप्रियः स्तोत्रं स्तुतिः स्तोतारणप्रियः पूर्णः पूरयिता पुण्यः पुण्यकीर्तिरमा पुण्यकीर्तिरणामयः मनोजवस्तीर्धकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुरुसु मनाहवे सद्गति संस्कृति सत्ता सद्बुद्धिः सत्परायणः सूरसेनो यदुश्रेष्ठः सन्निवासः सुयामुनः भूतावासो वासुदेवः सर्वासुनिलयो नलः दर्पः दर्पधो दृप्तो दुर्धुरो दापराजितः गोविन्दाय नमः। ओ विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तः शतमूर्तिः शताननः एकोनैकः सवः कः किं यत्तत्पदमनुत्तमम् लोकबन्धुर्गोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमांगो वरांगचन्दनांगदी विराहो विषमः शून्यो घृताशीरचलच्चलः अमानी मानदो मान्यो लोकस्वामी त्रिलोकतृप्त सुमेधा मेधजो धन्यः सत्यमेधाधराधरः तेजो वृषो द्युतिधरः सर्वशस्त्रवृथांवरः प्रग्रहो निग्रहो व्यग्रो नैक शृंगो गदाग्रजः चतुर्मूहच्चतुर्गति चतुरात्मा चतुर्भावच्चतुर्वेद विधेकपात् समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिहो शुभांगो लोकसारंगा सुतन्तुस्तन्तुवर्धनः इंद्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुंदरः सुन्दोरत्ननाभः सुलोचनः अर्को वाजसनः शृंगी जयन्तः
सर्वविज्ञैः सुवर्णबिन्दुरक्षोभ्यः सर्ववागीश्वरेश्वरः महाप्रधो महागर्थो महाभूतो महानिधिः कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनो नीलः अमृतांशोऽमृता वपुः सर्वज्ञः सर्वतोमुखः सुलभः सुरतः सिद्धः शत्रुजित् शत्रुतापनः न्यग्रोधो दुम्बरो स्वस्था चानुरान्ध्रणीषादनः सहस्रार्चिः सप्तजिह्वे सप्तैदाः सप्तवाहनः अमूर्तिरनघो चिन्त्यो भयकृद् भयानाशनः अनुर्वः कृशः स्थूलो गुणभ्रो निर्गुणो महान् अद्रुतः स्वद्रुतः स्वास्यः प्राज्ञांसो वंशवर्धनः भारभृत्खदितो योगी योगीशः सर्वकामदः आश्रमः श्रमणः क्षामः सुवर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयिता दमः अपराजितः सर्वसहो नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्रायः प्रियार्होर्हः प्रियकृत्प्रीतिवर्धनः विहाय सगतिर्ज्योतिः सुरीचिर्हुतु भुर्गिभुः रविर्विरोचनः सूर्यः सविता रविलोचनः अनन्तो हुतभुग्भोक्ता सुखदो नैकजोग्रजः अनिर्विणः सदामर्षि लोकाधिष्ठानमद्भुतः सनातनतमः कपिलः कपिरव्ययः स्वस्तिधः स्वस्ति कृत् स्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणः ॐ अरौद्रः कुण्डली चक्री विक्रम्यूर्जित शासनः शब्दातिगः शब्दसः शिशिरः सर्वरीकरः अक्रूरः पेशलो दक्षो दक्षिणः क्षमीनां वरः विद्वत्तमो वीतवयः पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः
विराहो रक्षणः संतो जीवनः पर्यवस्थितः अनन्तरूपो नन्तश्रीर्जितमन्युर्बं यापः चतुरस्रो गभीरात्मविदिशो व्यादिशो दिशः अनादिर्भूर्भुवः लक्ष्मीः सुवीरो रुचिराङ्गदः जननो जनजान्मादिर्भीमो भीमपराक्रमः ॐ अधारनिलयो धाता पुष्पहासः प्रजागरः ऊर्ध्वगः सत्पदाचारः प्राणदः प्रणवः पणः प्रमाणं प्राणनिलयः ॐ प्राणभृत् प्राणजीवनः तत्त्वान् तत्त्वविभे तत्त्वान् तत्त्वविधेकात्म जन्म मृत्युजरातिगः भूर्भुवः स्वस्तरुस्तारः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वः यज्ञो यज्ञपतिर्यज्वायज्ञाङ्गो यज्ञवाहनः यज्ञभृत् यज्ञकृद् यज्ञी यज्ञभुग् यज्ञसाधनः यज्ञान्तकृद् यज्ञगृह्य मन्नमन्नाद एव च आत्मयोनि स्वयं जातो वैशाखनः सामगायनः देवकीनन्दनः स्रष्टा क्षितीशः पापनाशनः शङ्खभ्रुन्नन्दकी चक्री शार्जधन्वागधारः रताङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः ॐ नमः इतीदं कीर्तनीयस्य केशवस्य महात्मनः नाम्नां सहस्रं दिव्यनामशेषेण प्रकीर्ततम् यैदन्ता शृणुयान्नित्यं याश्चापि परिकीर्तयेत् नाशुभं प्राप्तुं यात् किञ्चित् सोमूत्रेह च मानवः वेदान्तगो ब्राह्मणः स्यात् क्षत्रियो विजयी भवेत् वैश्यो धनुसमृद्धः स्यात् शूद्रः सुखमवाप्नुयात् धर्मार्थे प्राप्नुयद्धर्ममर्दार्थे चार्धमाप्नुयात् कामान् वाप्नुयात् कामी प्रजार्थे प्राप्नुयात् प्रजां भक्तिमायः सदोत्थाय शुचिस्तक्त मानसः
सहस्रं वासुदेवस्य नाम्नामेतत् प्रकीर्तमेत् यशः प्राप्तोति विपुलं ज्ञातिप्राधान्यमेव च अचलं श्रिय महाचलं श्रेयमाप्नोति श्रेयः प्राप्नोत्यनुत्तमम् न भयं क्वचिदाप्नोति वीर्यं तेजश्च निधन्ते भवत्यरोगो द्युतिमान् बलरूप गुणान्वितः रागार्तो मुच्युते रोगाद्बोद्धो मुच्येत बन्धनात् भयान्मुच्येत भीतस्तु मुच्येत पन्न आपदः दुर्गाण्यतितरत्यासु पुरुषः पुरुषोत्तमं स्तुवन्नामसहस्रेण नित्यं भक्तिसमन्वितः वासुदेवाश्रयो मर्त्यो वासुदेवपरायणः सर्वपापविशुद्धात्मा याति ब्रह्म सनातनम् न वासुदेवभक्ता नाम शुभं विद्यते क्वचित् जन्ममृत्युजराव्याधिभयं न्यावोपजायते इमं स्तवमधीयानाः श्रद्धा भक्ति समन्वितः युज्येतात्म सुखक्षान्ति श्री धृति स्मृति कीर्तिभिः न क्रोधो न च मत्सर्यं न लोभो न शुभामति भवन्ति कृतपुण्यनां भक्तानां पुरुषोत्तमे तोस्य चन्द्रार्कनक्षत्राखं दिशो भूर्महोदधी वासुदेवस्य वीर्येण विद्रुतानि महात्मनः सुसुरासुरगन्धर्व सयक्षोरग राक्षसं जगद्वशे वर्तेदं कृष्णस्य सचराचरम् इन्द्रियाणि मनोबुद्धि सत्त्वं तेजो बलं धृति वासुदेवात्मकस्य हो क्षेत्रं क्षेत्रज्ञ एव च सर्वगमनामाचारः प्रथमं परिकल्पते आचारप्रभवो धर्मो धर्मस्य प्रभुरोच्युतः ऋषयः पितरो देवमहाभूतानि धातवः जङ्गमं चेदं जगन्नारायणोद्भवम् योगो ज्ञानं तदा सांख्यं विद्याः शिल्पादिकर्म च वेदा शास्त्राणि विज्ञानमेतत्सर्वं जनार्दनात् एको विष्णुर्महाभूतं पृथग् दूतान्य
नेकशः त्रीन् लोकान् व्याप्य भूतात्मा भुक्तिं विश्वभुगव्यः इमं स्तवं भगवतो विष्णोर्स्यासेन कीर्तितं पठेद्य इच्छेत् पुरुषः श्रेयः प्राप्तं सुखानि च विश्वेश्वरमजं देवं जगतः प्रभवाप्ययं भुजन्ति ये पुष्कराक्षं न ते यान्ति पराभवम् न ते यान्ति पराभवमों नमः इति श्री विष्णु सहस्रनाम स्तोत्र संपूर्णम् కంప్లీట్ చేసింది. థ్యాంక్ యూ ఫర్ వాచింగ్. గోవిందా గోవిందా అంటూ మీకు నేను ఈ వీడియో క్లిప్పు ద్వారకాధీష్ గుజరాత్లో ఉన్నటువంటి ద్వారకాధీష్ మందిరంలో తీయడం జరిగింది. అది కాకుండా నేను ద్వారకా తిరుమల 2024లో మార్చిలో వెళ్ళినప్పుడు శ్రీ స్వామివారికి నేను శ్రీ విష్ణు సహస్రనామ స్తోత్రం చదువుతానని కొండపైన ఆ క్లిప్ తీసుకొచ్చి చదువుతానని ప్రామిస్ చేశాను. అందుగా నేను కొంచెం ప్రాక్టీస్ లేకపోయినప్పటికీ నాకు తెలిసిన కొద్దీ నాకు తెలుగు చదివి చాలా రోజులైంది, తప్పులుంటే క్షమించండి. సో శ్రీనివాసుడికి సేవ చేసుకోవడానికి నా వంతు సాయంగా శ్రీ విష్ణు సహస్రనామ స్తోత్రం చదవడం జరిగింది, మీకు వినిపించడం జరిగింది. నచ్చితే లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి. గోవిందా గోవిందా. ప్లీజ్ లైక్ దిస్ ఛానల్.